प्राक्कक्षायां लक्षणस्य यल्लक्षणम् असाधारणधर्मत्वम् इति तस्य परिष्कारः दृष्टः लक्ष्यतावच्छेदकसमनीयतत्वम् इति। लक्ष्यतावच्छेदकसमनीयतत्वस्यापि परिष्कारः दृष्टः लक्ष्यतावच्छेदकव्यापकत्वे सति लक्ष्यतावच्छेदकव्याप्यत्वम् इति। तत्र दलसार्थक्यमपि अस्माभिः चिन्तितम्। अस्यां कक्षायाम् अव्याप्तिः, अतिव्याप्तिः, असम्भवः इति यानि त्रीणि दूषणानि वर्तन्ते, तेषां दूषणानां दूषकताबीजं किम्, किमर्थम् इमानि दूषणत्वेन कथ्यन्ते इति चिन्तयामः। तत्र प्रथमतः अव्याप्तेः दूषकताबीजं किम्, किमर्थम् अव्याप्तिः एकः दोषः इत्युच्यते इति। तत्र हेतुः कः इति चेत् तत्र एवमस्ति, सर्वमपि लक्षणं लक्ष्ये इतरभेदं साधयति। इदमपि अस्माभिः पूर्वं दृष्टं, यथा गौः गवेतरभेदवती सास्नादिमत्वात् इति। सास्नादिमत्वं लक्षणं, गौः लक्ष्या भवति, लक्ष्यं भवति पक्षः, लक्षणं भवति हेतुः, लक्ष्येतरभेदः साध्यम् इति एतादृशस्थलम्। तथा द्रव्यं द्रव्येतरभेदवत् गुणवत्वात् इति। यदि अव्याप्ति घटितं लक्षणम्, अव्याप्तं लक्षणं यदि भवेत् तर्हि कथम् इति चेत्, एवं यदि अव्याप्तिग्रस्तं लक्षणं भवेत् तर्हि गौः गवेतरभेदवती कपिलत्वात् इति स्थलं स्यात्। कपिलत्वम् अव्याप्तिग्रस्तं लक्षणम्, एवम् अनुमानं तत्र प्रसज्यते। भवतु तर्हि कश्रमः इति चेत् तत्र इतोपि उदाहरणान्तरं द्रष्टुं शक्नुमः। द्रव्यं द्रव्येतरभेदवत् कर्मवत्वात् इति। कर्मवत्वं द्रव्यस्य अव्याप्तं लक्षणं, कपिलत्वमपि। तर्हि एतादृशं स्थलम् आपद्येत। एतादृशे स्थले सम्पन्ने सति एकः दोषः अनुमानस्थले निरूप्यते, विस्तारेण निरूप्यते। भागासिद्धिरिति दोषः तत्र भवति इति कृत्वा लक्षणं लक्ष्ये इतरभेदं साधयितुं न प्रभवति यदि तत् लक्षणम् अथवा लक्षणत्वेन अभिमतम् अव्याप्तिग्रस्तं भवेत्। भागासिद्धिरूपदोषो नाम कः पदार्थः इति चेत्, हेतोः पक्षैकदेश अवृत्तित्वं हि भागासिद्धिः। तत्र असिद्धिः स्वरूपासिद्धिः इति एकः हेत्वाभासः अस्ति। यदि हेतुः पक्षे नास्ति चेत् स्वरूपासिद्धिः। भागासिद्धिर्नाम हेतुः कस्मिंश्चित् पक्षे अस्ति, कस्मिंश्चित् पक्षे नास्ति इत्यभिप्रायः। नाम पक्षस्य कश्चन भागः प्रथमभागे अस्ति, द्वितीयभागे नास्ति, अतः भागे असिद्धिः, भागांशमादाय असिद्धिः भागासिद्धिरिति। यथा अत्र कपिलत्वं यद् अव्याप्तिग्रस्तं लक्षणं तत् कस्याञ्चित् गवि वर्तते, परन्तु सर्वासु गोषु नास्ति, अन्यस्याङ्गपि नास्ति। तस्मात् हेतुः पक्षे क्वचिदस्ति क्वचित् नास्ति इति आपत्तिः। कर्मवत्वमपि तथा। पृथिव्यादि चतुष्टयेषु मनसि च द्रव्यरूपे कर्मत्वं वर्तते, कर्मवत्वम् अस्ति, परन्तु आकाशादि विभुचतुष्टये कर्मवत्वं नास्ति। अतः द्रव्यं यत् पक्षः नाम द्रव्यत्वावच्छिन्नं पक्षः, तत्र कस्मिंश्चित् पक्षे अस्ति, कस्मिंश्चित् पक्षे हेतुर्नास्ति इत्यापद्यते। तस्मात् पक्षैकदेश अवृत्तित्वं भागसिद्धिः। तादृशी स्थितिः अव्याप्तिग्रस्तं लक्षणं भवति चेत् यदुक्तं स्थलं तत्र आपद्यते। तस्मात् यदि भागासिद्धिरूपदोषः अस्ति तर्हि लक्ष्येतरभेदं तल्लक्षणं साधयितुं न प्रभवति। यदव्याप्तिग्रस्तं लक्षणं तल्लक्ष्येतरभेदं साधयितुं न प्रभवति इति श्रमः। अतः तस्य लक्षणत्वेन ग्रहणं न सम्भवति। यदि तल्लक्षणं स्यात् तर्हि इतरभेदम् अवश्यं साधयेत्, साधयितुं न प्रभवति। इतरभेदसाधने तत्र दोषः अस्ति, भागासिद्धिरूपदोषः। तस्मात् तत्र साधयितुं न प्रभवति चेत् मास्तु, तल्लक्षणमेव नास्तु इति। तस्मात् लक्षणमेव नास्ति तर्हि कश्चित् दोषः अस्ति इति वक्तव्यं। लक्षणे कः दोषः इति चेत् अव्याप्तिरूपदोषः इति। सम्यक्। तस्मात् यदि अव्याप्तिग्रस्तं लक्षणं भवेत् तर्हि भागासिद्धिरिति दोषः प्रसज्यते इति। तस्मात् अव्याप्तिः एकः दोषः इति स्वीक्रियते। द्वितीयम्, अतिव्याप्तिग्रस्तं यदि लक्षणं भवेत् तर्हि कः दोषः इति चेत् तत्रापि अतिव्याप्तं लक्षणमस्ति शृङ्गित्वम् इति। गोः कृते शृङ्गित्वम् अतिव्याप्तं लक्षणं।
तस्मात् स्थलमेवं भवेत्। यदि अतिव्याप्तिग्रस्तं लक्षणत्वेन स्वीक्रियते तर्हि गौः गवेतरभेदवती शृङ्गित्वात् इति स्थलम्। अत्र द्रव्यं द्रव्येतरभेदवत् सत्तावत्वादिति। अत्र शृङ्गित्वं गवि अपि अस्ति, पक्षे अस्ति एव, परन्तु पक्षं त्यक्त्वा अन्यत्रापि वर्तते यत्र साध्यं नास्ति। तादृशस्थलेपि शृङ्गित्वं वर्तते। इदमेव साधारणमिति। अत्र पक्षेऽप्यस्ति नाम सपक्षेऽप्यस्ति विपक्षेऽप्यस्ति शृङ्गित्वं। सपक्षाः विपक्षाः भवन्ति यत्र अजादयः महिषी, तत्रापि शृङ्गित्वमस्ति। एवं द्रव्यं द्रव्येतरभेदवत् सत्तावत्वादिति द्वितीयं स्थलम्। अत्रापि तुल्या स्थितिः। द्रव्येतरभेदः द्रव्ये एव वर्तते, परन्तु सत्ता कर्मण्यप्यस्ति। तर्हि विपक्षः अस्ति अत्र गुणः कर्म इति, तत्रापि हेतुर्वर्तते, विपक्षेऽपि हेतुरस्ति इति कृत्वा अत्र व्यभिचाररूपदोषः, व्यभिचारः इति दोषः स्यात्। व्यभिचारो नाम कः पदार्थे इति चेत् साध्याभावाधिकरणवृत्तित्वम्, अयं व्यभिचारपदार्थः। अस्यापि व्यभिचारपदार्थस्य विस्तारेण निरूपणम् अनुमानखण्डे भविष्यति। इदानीं सामान्यतः व्यभिचाररूपदोषः अत्र भवति इत्यस्मात् हेतोः अतिव्याप्तिग्रस्तं यत् तद् लक्षणत्वेन न स्वीक्रियते इति। इदमेव अतिव्याप्तेः दोषत्वाङ्गीकारे बीजम्। साध्याभावाधिकरणेऽपि यदि हेतुरस्ति तर्हि प्रकृतस्थले साध्यमस्ति वा साध्याभावः अस्ति वा इति संशयः स्यात्। अतः सः हेतुः साध्यं साधयितुं न प्रभवति इत्यभिप्रायः। तृतीयः दोषः अस्ति असम्भवः। यदि असम्भवग्रस्तं लक्षणं भवेत् तर्हि स्थलं कथम् इति चेत् गौः गवेतरभेदवती एकशभवत्वा इति गोस्थले। द्रव्यलक्षणे तावत् द्रव्यं द्रव्येतरभेदवत् गगनात् इति स्थलम्। एकशभवत्वं गोः असम्भविलक्षणम्, गगनमपि द्रव्यस्य असम्भविलक्षणम्। कस्मिंश्चिदपि द्रव्ये समवायादिसम्बन्धेन गगनं नास्ति इति। एवञ्च गवि अपि एकशभवत्वं नास्ति इति। तस्मात् इदं द्वयमपि यथाक्रमम् असम्भविलक्षणमस्ति। एवं यदि स्वीक्रियते तर्हि सुरूपासिद्धिरूपदोषः अत्र अस्ति। सुरूपासिद्धिर्नाम हेतोः पक्षे अविद्यमानत्वं, पक्षे हेतुरेव नास्ति इति स्थितिः आपद्यते। स्वरूपासिद्धिरूपदोषः। यदि पक्षे हेतुर्नास्ति तर्हि कथं तत् साध्यं साधयितुं प्रभवेत्? नैव सम्भवति इति कृत्वा अत्रापि साध्यसाधने इदं यत् असम्भविलक्षणं तत् न समर्थम् इति कृत्वा अस्य दोषत्वं स्वीक्रियते। तथा च स्वरूपासिद्धिरिति दोषः स्यात्। स्वरूपासिद्धिर्नाम कः इति चेत् पक्षे हेतोः अभावः एव स्वरूपासिद्धिः, पक्षे हेतुर्नास्ति। भागासिद्धिः स्वरूपासिद्धिः, अनयोर्मध्ये इदं वैलक्षण्यं। स्वरूपासिद्धिर्नाम पक्षे हेतुः नैव वर्तते इति, भागासिद्धिर्नाम पक्षे एकदेशे हेतुर्नास्ति, अन्यत् कस्मिंश्चित् पक्षे अस्ति कस्मिंश्चित् पक्षे नास्ति इति चेत् भागासिद्धिः, क्वचिदपि पक्षे नास्ति इति चेत् स्वरूपासिद्धिः। प्रकृतस्थले यदि असम्भविग्रस्तं लक्षणं भवेत् तर्हि स्वरूपासिद्धिरूपदोषः अस्ति इति कृत्वा असम्भविग्रस्तं यत् तस्य दोषत्वम् अङ्गीक्रियते, तस्मात् तद् लक्षणं भवितुं नार्हति इति। एतावता अव्याप्तादीनां दूषणानां दूषकताबीजं किम् इति दृष्टम्। इतोपि तत्र विशेषतश्चिन्तयामश्चेत् दूषणानि यानि वर्तन्ते तानि लक्ष्यतावच्छेदकसमनीयतत्त्वं विघटयन्ति। अस्माभिः किं चिन्तितमिति चेत् यत्र यत्र लक्ष्यतावच्छेदकं तत्र तत्र लक्षणमपेक्षते। नाम कः अभिप्रायः? यद्यद् लक्ष्यं तत् सर्वं लक्षणयुक्तम् अपेक्षते, किञ्च यद्यद् लक्षणयुक्तं तत् सर्वमपि लक्ष्यम् अपेक्षते, विपरीतमपि सम्भवति। यत्र यत्र लक्ष्यतावच्छेदकं तत्र तत्र लक्षणं, यत्र यत्र लक्षणं तत्र तत्र लक्ष्यतावच्छेदकम् इति। नाम एवम् उदाहरणत्वेन यदि स्वीकुर्मश्चेत् या या गौः सा सर्वापि सास्नादिमति, या या सास्नादिमति सा सर्वापि गौः। प्रथमतः या या गौः सा सर्वापि सास्नादिमती इत्युच्यते चेत् गवि क्वचित् सास्नादिमत्वमस्ति क्वचित् नास्ति इति स्थितिर्वार्यते। या या गौः सर्वापि गौः सास्नादिमती एव इत्यभिप्रायः। द्वितीयं या या सास्नादिमती सा सर्वापि गौः, नाम सास्नादिमत्वं
गान् त्यक्त्वा अन्यत्र नास्ति इति द्वितीयव्याप्त्या लभ्यते। याया सास्नादिमती सा सर्वापि गौः इति तर्हि गान् त्यक्त्वा अन्यत्र सास्नादिमत्वं नास्ति। याया सास्ना सा गौः एव न त्वन्यः प्राणी इति। एवं लक्ष्यतावच्छेदकसमनेतत्वं लक्षणस्य अस्ति इति अस्माभिः पूर्वमेव दृष्टं। प्रकृते इदानीं दोषयुक्तं यदि लक्षणं भवेत् तर्हि यद् लक्ष्यतावच्छेदकसमनेतत्वं तद् वक्तुं न शक्यते इति, तद् निरूपयितुं न शक्यते। कथम् इति चेत् अतिव्याप्तिः इति यदि दोषः स्यात् तर्हि लक्ष्यतावच्छेदकव्याप्यत्वं विघटयति। को लक्षणे लक्ष्यतावच्छेदकव्याप्यत्वं विघटयति। नाम अयम् अभिप्रायः, याया यद्यत् शृङ्गी तत् सर्वं गौः इति वक्तुं न शक्नुमः, व्याप्यत्वं नास्ति। याया गौः सा सर्वापि शृङ्गिणी इति सम्भवति, परन्तु यद्यत् शृङ्गी तत् सर्वं गौः इति वक्तुं न शक्नुमः। किमर्थं? यद्यत् शृङ्गी इति पदेन अजायाः अपि ग्रहणं सम्भवति, महेश्याः अपि ग्रहणं सम्भवति, सा सर्वापि गौः इति वक्तुं न शक्नुमः। अतः लक्ष्यतावच्छेदकव्याप्यत्वं यद्यत् शृङ्गी तत् सर्वं गौः इति वक्तुं न प्रभवामः। लक्षणं लक्ष्यतावच्छेदकं प्रति व्याप्यं न भवति अतिव्याप्तिग्रस्तं लक्षणमस्ति चेत्। अतः द्वेधा अपि व्याप्तिरिष्टा। याया सास्नादिमती सा सर्वापि गौः, याया गौः सा सर्वापि सास्नादिमती इति द्वेधा अपि व्याप्तिरिष्टा। तत् अत्र व्याप्यत्वं, लक्षणे यद् व्याप्यत्वम् एका व्याप्तिः अत्र वक्तुं न शक्यते इति कृत्वा अतिव्याप्तिः लक्षणस्य यद् लक्षणं लक्ष्यतावच्छेदकसमनेतत्वं तद्विघटयति। एवञ्च अव्याप्तिः असम्भव इति द्वयमपि लक्ष्यतावच्छेदकव्याप्यत्वं विघटयति द्वयमपि। यथा यद्यत् याया गौः सा सर्वापि कपिलरूपवती इति वक्तुं न शक्नुमः। लक्ष्यतावच्छेदकव्यापकत्वं नाम लक्षणं व्यापकं नाम तत्तत् इत्यत्र व्यापकं निवेशनीयं। तस्मात् याया गौः सा सर्वापि कपिलरूपवती इति वक्तुं न प्रभवामः। किमर्थं? याया गौः इत्यनेन श्वेतगौः अपि धर्तुं शक्नुमः, परन्तु श्वेतगौः कपिलरूपवती नास्ति इति कृत्वा लक्ष्यतावच्छेदकव्यापकत्वं लक्षणस्य नास्ति। किञ्च असम्भविग्रस्तं लक्षणं, याया गौः सा सर्वापि एकशफवती इत्यपि वक्तुं न प्रभवामः। किमर्थं? नास्ति, एकशफवत्वं तत्र नास्ति। अत्र असम्भवलक्षणे विपरीतमपि, यद्यदेकशफवत्वं तत् सर्वं गौः इत्यपि वक्तुं न प्रभवामः। अतः असम्भवग्रस्तं यद् लक्षणं तद् लक्ष्यतावच्छेदकव्याप्यत्वमपि विघटयति, लक्ष्यतावच्छेदकव्यापकत्वमपि विघटयति सामान्यरीत्या। एवं व्याप्त्यादिकमादाय चिन्तयामश्चेत् द्वयमपि विघटयितुं प्रभवति। अव्याप्तिस्तु लक्ष्यतावच्छेदकव्यापकत्वम् अवश्यं विघटयति। किमर्थम् अत्र व्यापकत्वस्थाने असम्भवः निवेशितः इति चेत् परिष्कारादिकम् आदाय यदा वयं चिन्तयामः, एतत् लक्ष्यतावच्छेदकाभावाधिकरणनिरूपितवृत्तित्वाभावः इत्यादिकमादाय यदा चिन्तयामः, कदाचित् असम्भविग्रस्तं लक्षणं तत्र एतत् वक्तुं प्रभवामः। अत्र अस्माभिः पूर्वं दृष्टमस्ति, लक्ष्यतावच्छेदकव्याप्यत्वं कदाचित् भवेत्। लक्ष्यतावच्छेदकाभावाधिकरणनिरूपितवृत्तित्वाभावः कपिलत्वे अस्ति। अतः परिष्कारानुरोधेन यदि चिन्तयामः तर्हि तत्र व्याप्यत्वं वक्तुं शक्नुमः, गगनादिषु वक्तुं शक्नुमः। परन्तु एकशफवत्वं स्वीक्रियते तर्हि लक्ष्यतावच्छेदकाभावाधिकरणं भवति अश्वः, तन्निरूपितवृत्तित्वमेव एकशफवत्वे अस्ति इति कृत्वा अत्र व्याप्यत्वं न घटते। गगनादिरूपं असम्भविलक्षणं कपिलत्वरूपम् अव्याप्तिग्रस्तं लक्षणं यदि भवति तर्हि कदाचित् व्याप्यत्वमपि घटते इति। सर्वं यत् अव्याप्तिग्रस्तं लक्षणं तत्र व्याप्यत्वं घटते इति निर्बन्धो नास्ति। कानिचन तथा अव्याप्तिग्रस्तानि असम्भवग्रस्तानि लक्षणानि तेषु व्याप्यत्वं घटते इति कृत्वा अत्र विशेषतः व्यापकत्वं विघटयति एतद्वयमपि इति अत्र व्यापकत्वस्थाने एव अनयोः निवेशः कृतः। कदाचित् असम्भविग्रस्तं लक्षणं व्याप्यत्वमपि विघटयति, तत्र श्रमः नास्ति। गगनादिकं मनसि निधाय अत्र व्यापकत्वस्थाने अस्य निवेशः कृतः।
तस्मात् अतिव्याप्तिः लक्ष्यतावच्छेदकव्याप्यत्वं लक्षणस्य विघटयति, अव्याप्तिः असम्भवः इति यद्दोषद्वयं तद् लक्ष्यतावच्छेदकव्यापकत्वं यद्लक्षणस्य तद्विघटयति इति कृत्वा एतेषां लक्षणत्वं नेष्टम्। अतः इमानि लक्षणानि अव्याप्तिग्रस्तम् अतिव्याप्तिग्रस्तम् असम्भवग्रस्तं यत् तद् लक्षणत्वेन न स्वीक्रियते इति। एतावता तत्र किमर्थं दोषयुक्तं लक्षणत्वेन न स्वीक्रियते इति अस्माभिर्दृष्टम्। अग्रिमकक्षायां लक्षणस्य किं प्रयोजनम् इत्यस्मिन् अंशे मतद्वयं वर्तते। तद् मतद्वयं विशेषतः चिन्तयामः। प्रथमपक्षः स्वीक्रियते तर्हि कः दोषः, स्थितिः कीदृशी भवेत्। द्वितीयपक्षः स्वीक्रियते तर्हि स्थितिः कीदृशी, तत्र दोषः अस्ति न वा, प्रथमपक्षे प्रसक्तः दोषः द्वितीयपक्षे वार्यते वा इत्यादिकं सर्वम् अग्रिमकक्षायां पश्यामः।